श्री नृसिंहऋणमोचन स्तोत्र देवता कार्य सिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं
कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं
ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये।
आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये।
क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं
नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं
श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्नृणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अन्नृणे जायते सत्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंयुक्तम्
अंद्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। देवता कार्य सिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहेः पीडितानां भक्तानामभयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंयुक्तम् अंद्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्।